ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्ताली वार्ताली वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः। रुन्धे रुन्धिनी नमः। जम्भे जम्भिनी नमः। मोहे मोहिनी नमः। स्तम्भे स्तम्भिनी नमः। सर्वदुष्ट प्रदुष्टानां सर्वेषां सर्ववाक्सिद्ध चक्षुर्मुखगति जिह्वास्तम्भनं कुरु कुरु शीघ्रं वश्यं कुरु कुरु ऐं ग्लौं ठः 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 हुं अस्त्राय फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्ताली वार्ताली वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः। रुन्धे रुन्धिनी नमः। जम्भे जम्भिनी नमः। मोहे मोहिनी नमः। स्तम्भे स्तम्भिनी नमः। सर्वदुष्ट प्रदुष्टानां सर्वेषां सर्ववाक्सिद्ध चक्षुर्मुखगति जिह्वास्तम्भनं कुरु कुरु शीघ्रं वश्यं कुरु कुरु ऐं ग्लौं ठः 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 हुं अस्त्राय फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्ताली वार्ताली वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः। रुन्धे रुन्धिनी नमः। जम्भे जम्भिनी नमः। मोहे मोहिनी नमः। स्तम्भे स्तम्भिनी नमः। सर्वदुष्ट प्रदुष्टानां सर्वेषां सर्ववाक्सिद्ध चक्षुर्मुखगति जिह्वास्तम्भनं कुरु कुरु शीघ्रं वश्यं कुरु कुरु ऐं ग्लौं ठः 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 हुं अस्त्राय फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्ताली वार्ताली वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः। रुन्धे रुन्धिनी नमः। जम्भे जम्भिनी नमः। मोहे मोहिनी नमः। स्तम्भे स्तम्भिनी नमः। सर्वदुष्ट प्रदुष्टानां सर्वेषां सर्ववाक्सिद्ध चक्षुर्मुखगति जिह्वास्तम्भनं कुरु कुरु शीघ्रं वश्यं कुरु कुरु ऐं ग्लौं ठः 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 हुं अस्त्राय फट् स्वाहा।